अपराधादि राजस्य अतिक अहमदस्य तद्भ्रातुः अशरफस्य च प्रयागराजे हत्यायाः अनन्तरं समस्ते राज्ये प्रवर्तितः सञ्चाररोधादेशः नैकेषु जनपदेषु प्रतिषेधिता अन्तर्जालसेवा अनवधानता प्रसंगे 17 आरक्षिणः निलम्बायितः मुख्यमन्त्रिणा घोषिता अन्वीक्षणायोगस्य रचना दिल्ल्याः नूतन मद्य नीतौ कथित वञ्चना प्रकरणे दिल्ल्याः मुख्यमंत्री अरविंद केजरीवालः अद्य केन्द्रीयान्वेषणाधिकरणस्य पुरतः उपस्थास्यति दिल्ल्यारक्षिबलेन सीबीआई इत्यस्य मुख्यालयं परितः प्रवर्तितः सञ्चाररोधादेशः प्रदर्शनकर्तृन् विरुद्ध्य भविष्यति कठोर कार्यान्वयनम् केन्द्रीय गृहमंत्री अमित शाह महाराष्ट्रस्य गोवायाः च यात्रायां गृहमंत्री रायगढ़ मध्ये डॉक्टर अप्पा साहेब धर्माधिकारी इत्यस्मै महाराष्ट्र भूषण प्रदान समारोहे भजिष्यति सहभागम् गोवायां च संबोधयिष्यति एकां जनसभां कर्णाटके आगामी विधानसभा निर्वाचनानां कृते नामांकन प्रक्रिया तीव्री भूता विधानसभा निर्वाचनानां कृते भाजपा दलेन 12-200 संख्याकानां कांग्रेस दलेन च 90-200 संख्याकानां प्रत्याशीनां नामानि घोषितानि राज्ये मे मासस्य 10 दिनांके भविष्यति मतदानम् केन्द्रीय विदेश राज्य मंत्री पदासीना मीनाक्षी लेखी अद्य आरभ्य क्रोएशियायाः स्लोवेनियायाः च चतुर्दिवसीय यात्रायां यात्रावसरे उभयोः देशयोः मध्ये सम्बन्धान् सुदृढीकर्तुं द्वैपाक्षिक विषयेषु भविष्यति मन्त्रणा विदेश राज्य मंत्री पदासीना भूरि अन्य कार्यक्रमेषु अपि करिष्यति सहभागम् आईपीएल क्रिकेट प्रतियोगितायाम् अद्य मुंबई इंडियंस दलस्य कोलकाता नाइट राइडर्स दलस्य च भविष्यति सामुख्यम् अपरत्र च भविष्यति गुजरात टाइटन दलस्य स्पर्धा राजस्थान रॉयल्स दलेन साकम् अभिवादय अहमस्मि युवराज भट्टराई अत्र भवताम् भवतीनां च स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे अथ वार्ताः विस्तरेण अपराधादि राजस्य अतिक अहमदस्य तदीय भ्रातुः अशरफ अहमदस्य च ह्यः गोलिका प्रहारेण हत्या जाता द्वौ अपि चिकित्सकीय निरीक्षणार्थं चिकित्सालयं प्रति नियमानौ आस्ताम् तदा एव वार्ताहरस्वरूपे आगतैः त्रिभिः आक्रान्तृभिः समीपतः एव द्वौ भ्रातरौ एव उद्दिश्य गोलिका प्रहारः कृतः सूत्रानुसारेण हत्यायां सम्मिलिताः त्रयः एव ते आक्रान्तारः निगडिताः सन्ति तैः गोलिका प्रहरणाय या भुशुण्डिका प्रयुक्ता आसीत् सा अपि आरक्षिबलेन आसादिता अस्ति आरक्षिबलेन तावत् हत्याप्रकरणम् एतद् आलक्ष्य अन्वीक्षणाभियानं समग्रं सवेगं प्रवर्तितमस्ति तावत् अतीकाश्रफयोः पार्थिवशरीरे चिकित्सालयं प्रति प्रापिते स्तः अत्रान्तरे मुख्यमंत्री योगी आदित्यनाथ समग्र घटनाक्रमम् आलक्ष्य आरक्ष्याधिकारिभिः सह संवादं कृतवान् मुख्यमन्त्रिणा एतस्मात् हत्याकाण्डात् परम् उच्चस्तरीय समुपवेशनम् आकारितमस्ति अथ अत्र हत्याकाण्डम् आलक्ष्य त्रिसदस्यीय न्यायिक समितिः अपि घटिता अस्ति उत्तरप्रदेशे सुरक्षाम् आलक्ष्य 44-101 धारा प्रवर्तिता अस्ति सुरक्षायाम् अनवधानताम् आश्रित्य घटनास्थले उपस्थिताः 17 आरक्षिणः तत्कालतः एव निलम्बिताः सन्ति आरक्षिभिः जाते संघट्टे मारितस्य अपराधाधिराजस्य अतिक अहमदस्य पुत्रस्य पार्थिवं शरीरं प्रभूत सुरक्षा व्यवस्थायाः मध्ये यथा विधानं धरित्र्यां स्यायितम् एतन्मध्ये शान्ति व्यवस्था स्थापनार्थम् अधिक संख्यायाम् आरक्षिबलानि तत्र सन्नद्धानि लक्षितानि तावद् उत्तरप्रदेश प्रशासनेन पुनरपि सबलमुक्तं यत् प्रदेशे अपराधेभ्य च शून्य सहन नीतिः साकल्येन प्रवर्तमाना अस्ति केन्द्रीय गृहमंत्री अमित शाह महाराष्ट्रस्य गोवायाः च यात्रायां गृहमंत्री रायगढ़ मध्ये डॉक्टर अप्पा साहेब धर्माधिकारी इत्यस्मै महाराष्ट्र भूषण प्रदान समारोहे भागं भजिष्यति गोवायां च अद्य सः एकां जनसभाम् अपि संबोधयिष्यति
भाजपा दलेन आगामी वर्षस्य लोकसभा निर्वाचनां सज्जतार्थं समारब्धास्ति योजना। एतद् आश्रित्य गृहमंत्री अमित शाह अद्य गोवायाः पोंडा मध्ये जनसभां करिष्यति। एतद् हि निर्वाचनाभियानस्य प्रारंभः कथ्यते। गोवा प्रदेशस्य भाजपा दलस्य महासचिवः नरेन्द्रः सवाईकरः उक्तवान् यत् श्री शाह रविवासरे अपराह्णे 3:30 तत्र प्राप्स्यति। तदनु असौ संघटनात्मक विषयेषु परिचर्चार्थं दलस्य पदाधिकारिभिः साकं उपवेशनम् आचरिष्यति। अत्रान्तरे अमित शाह फर्मागुडी नगरे एकां जनसभां अपि संबोधयिष्यति। दिल्ल्याः नूतन मध्यनेतौ कथित भ्रष्टाचार प्रसंगे परिपृच्छार्थं मुख्यमंत्री अरविंद केजरीवालः सीबीआई इति केन्द्रीयान्वेषणाभिकरणेन समनपत्र प्रेषणपूर्वकम् अद्य आकारितः अस्ति। एतदनन्तरं दिल्ल्याः राजनीतिः पुनः घर्मीभूता अस्ति। आम आदमी पार्टी दलेन सीबीआई द्वारा केजरीवालस्य कृते प्रेषितं समनपत्रं भाजपायाः केन्द्र सर्वकारस्य च षड्यन्त्रं प्रतिपाद्यते। आसवनीति वञ्चनां सन्दृभ्य सीबीआई अभिकरणं अद्य केजरीवालेन साकं परिपृच्छां करिष्यति। कर्णाटके आगामी विधानसभा निर्वाचनानां कृते नामांकन प्रक्रिया तीव्री भूता अस्ति। विधानसभा निर्वाचनानां कृते भाजपा दलेन तावत् 12-200 संख्याकानां अथ च कांग्रेस दलेन 90-200 संख्याकानां प्रत्याशिनां नामानि घोषितानि सन्ति। अवधातव्यं यत् एतद् राज्ये मे मासस्य 10 दिनांके मतदानं अनुष्ठास्यते। केन्द्रीय विदेश राज्य मंत्री पदासीना मीनाक्षी लेखी अद्य आरभ्य क्रोएशियायाः स्लोवेनियायाः च चतुर्दिवसीय यात्रायाम् अस्ति। भारतीय समुदायं सम्मिल्य सा एकस्मिन् योग सत्रे प्रतिभागं करिष्यति। क्रोएशिया देशस्य जाग्रेव विश्वविद्यालयं संप्राप्य सा तत्रत्याचार्यः समं अपि संवादं विधास्यति। तावत् क्रोएशिया देशस्य यात्रानन्तरं सा स्लोवेनिया देशं सम्प्राप्य अपि तत्र अनेकेषु कार्यक्रमेषु सहभागितां कुर्यात्। तावत् एतस्याः यात्रायाः क्रमे उभयोः देशयोः मध्ये सम्बन्धान् सुदृढीकर्तुं द्वैपाक्षिक विषयेषु मन्त्रणा अपि भविष्यति। प्रधानमंत्री श्री नरेन्द्र मोदी ह्यः वर्ल्ड बैंक इत्यस्य कार्यक्रमाय दृश्य श्रव्य तन्त्राश्रितं सन्देशं प्रदत्तवान्। तत्र तेन उक्तं यत् जलवायु परिवर्तनं विरुध्य संघर्षः केवलं उपवेशन प्रकोष्ठे उपवेश्य कर्तुं न शक्यते, अपितु गृहसन्धिकायाम् उपविश्य एव जलवायु परिवर्तनं विरुध्य प्रभावी विचारः कर्तुं शक्यते। तदानीम् एव जनान्दोलनरूपत्वं सम्मुखम् आयायात्। जलवायु परिवर्तन समाह्वानं समाधातुं वैश्विक संस्थानां भूमिकाम् उद्देश्य अपि प्रधानमन्त्रिणा सबलम् उक्तम्। केन्द्रीय गृहमन्त्री भाजपा दलस्य वरिष्ठः नेता च अमित शाह राजस्थानस्य भरतपुरे बूथ इति कुटीराध्यक्ष संकल्प महासम्मेलनं सम्बोधितवान्। अस्मिन् अवसरे असौ राजस्थानस्य अशोक गहलोत सर्वकारे प्रकामं निशित वाग्वाणान् प्राहरत्। अमित शाहेन गहलोत सर्वकारस्य तुष्टीकरणस्य नीतौ अपि भूरि प्रहाराः कृताः। अमुना प्रोदितं यत् मतप्राप्त्यर्थम् उपद्रवाचरणस्य दुर्व्यवहारस्य च यन्मुक्तता गहलोत सर्वकारेण प्रदत्ता अस्ति तत्कृते राजस्थानस्य जनता कदापि नैव क्षमिष्यते। दिल्ल्याः सर गंगाराम चिकित्सालय मार्गस्थिते बालभारती पब्लिक स्कूल इत्याख्ये प्रशासनेतर विद्यालये ऐषमः अप्रैल 15 ह्यः बहुदेशीयेषु अन्ताराष्ट्रियेषु विश्वविद्यालयेषु शिक्षाक्षेत्रे छात्राणां जीवन निर्वाणार्थं मल्टी कंट्री यूनिवर्सिटी एजुकेशन फेयर इति अन्ताराष्ट्रिय शैक्षिक मेलकं बृहद्रीत्या आयोजितम्। एषः कार्यक्रमः प्रधानाचार्यस्य श्री एलवी सहगलस्य मार्गदर्शने नेतृत्वे च विशेषरूपेण उच्चमाध्यमिक विद्यालयस्य छात्रेभ्यः समनुष्ठितः आसीत्।
येन इमे छात्राः विविधैः अन्ताराष्ट्रियविश्वविद्यालयैः प्रतिनिधिभिः साकं परिचर्चापूर्वकं निजशैक्षिकजीवनोन्नयनाय के के शैक्षिकविकल्पाः विदेशेषु उपलब्धाः वर्तन्ते इति विषये अपि ज्ञातुं प्रभवेयुः। साकमेव वैदेशिक शिक्षायाः कृते शिक्षा ऋणं कथं कुतः च प्राप्तुं शक्यते इत्येतद् विषये अपि छात्राणां मार्गदर्शनं विहितम्। अस्याः एजुकेशन फेयर चर्चायाः अन्तर्गतं 45 विश्वविद्यालयानां प्रवेश प्रतिनिधिभिः सह युगपदेव एकत्र सम्मुखी भवनमपि छात्राणां कृते महान् अवसरः सिद्धः। आईपीएल क्रिकेट प्रतियोगितायां अद्य मुंबई इंडियंस दलस्य कोलकाता नाइट राइडर्स दलस्य च भविष्यति सामुख्यम्। अपरत्र च गुजरात टाइटन दलस्य स्पर्धा राजस्थान रॉयल्स दलेन साकं भविष्यति। ह्य आरसीबी दलेन डेल्ही कैपिटल्स दलं पराजितम्। पंजाब किंग्स दलेन लखनऊ सुपर जायंट्स दलं पराजितम्। प्रिय वीक्षकाः, वार्तावली कार्यक्रमस्य पुनः प्रसारणं वार्ता प्रसारणात् परं अर्थात् 7:30 भविष्यति। दुःखानि च सुखानि च India is the Veda Bhumi and is the Vishwa Guru of the world. Dil hai mushkil jeena yahan, zara hat ke, zara bach ke, ye hai Bombay meri jaan. एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।